श्रीहनुमानस्तोत्रम् नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं शयाति नरकं ध्रुवम् श्रीहनुमते नमः। हनुमते नमः। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं शयाति नरकं ध्रुवम् श्रीहनुमते नमः। हनुमते नमः। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं शयाति नरकं ध्रुवम् श्रीहनुमते नमः। हनुमते नमः। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा
तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् श्रीहनुमते नमः। हनुमते नमः। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् श्रीहनुमते नमः। हनुमते नमः। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् श्रीहनुमते नमः। हनुमते नमः। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः
त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं शयाति नरकं ध्रुवम् श्रीहनुमते नमः। हं हनुमते नमः। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं शयाति नरकं ध्रुवम् श्रीहनुमते नमः। हं हनुमते नमः। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं शयाति नरकं ध्रुवम् श्रीहनुमते नमः। हं हनुमते नमः। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः
यः करोत्यत्र सन्देहं शयाति नरकं ध्रुवं। श्रीहनुमते नमः। हं हनुमते नमः। नमामि दूतं रामस्य सुखदं च सुरद्रुमं। श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं। नानारत्नसमायुक्तकुण्डलादिविराजितं। द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं क्षणमाशाभ्यन्तरं खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं शयाति नरकं ध्रुवं। श्रीहनुमते नमः। हं हनुमते नमः। नमामि दूतं रामस्य सुखदं च सुरद्रुमं। श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं। नानारत्नसमायुक्तकुण्डलादिविराजितं। द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं क्षणमाशाभ्यन्तरं खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं शयाति नरकं ध्रुवं। श्रीहनुमते नमः। हं हनुमते नमः। नमामि दूतं रामस्य सुखदं च सुरद्रुमं। श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं। नानारत्नसमायुक्तकुण्डलादिविराजितं। द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमैः। धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं क्षणमाशाभ्यन्तरं खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं शयाति नरकं ध्रुवं। श्रीहनुमते नमः। हं हनुमते नमः। नमामि दूतं रामस्य सुखदं च सुरद्रुमं। श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं। नानारत्नसमायुक्तकुण्डलादिविराजितं।
द्वात्रिंशुलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थै लभते पुत्रं यशोर्थै लभते यशः विद्यार्थै लभते विद्यां धनार्थै लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् श्रीहनुमते नमः। हनुमते नमः। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वात्रिंशुलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थै लभते पुत्रं यशोर्थै लभते यशः विद्यार्थै लभते विद्यां धनार्थै लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् श्रीहनुमते नमः। हनुमते नमः। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वात्रिंशुलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थै लभते पुत्रं यशोर्थै लभते यशः विद्यार्थै लभते विद्यां धनार्थै लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् श्रीहनुमते नमः। हनुमते नमः। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वात्रिंशुलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यै पञ्चखाद्यैश्च शक्तितः
भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं शयाति नरकं ध्रुवम् श्रीहनुमते नमः। हं हनुमते नमः। नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वात्रिंशलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैषद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं शयाति नरकं ध्रुवम् श्रीहनुमते नमः। हं हनुमते नमः।